परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्या तदेव कवचं मम सहस्रशीर्षा पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देव पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म चापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यं मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशिरोऽवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देवदेवोत्तमपायदेहं पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म तापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यम् मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देव पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म सापल्यं न प्रयच्छतु <IECESTIVE> <N> ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यं मृत्युं तरति निर्भयः मृत्युं <inator> तरति निर्भयः मृत्युं <dressed> तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देव पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म सापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यं मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देवदेवोत्तमः पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म सापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यम् मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षापुरुषो पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देवदेवोत्तमः पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म सापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यं मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षापुरुषो पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशरात्सुतानाधा आत्मानं मे सदावतु देवदेवोत्तमः पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म सापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यं मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देवदेवोत्तमः पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म सापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यं मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षापुरुषो पुरुषो प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशरात्सुतानाधा आत्मानं मे सदावतु देवदेवोत्तमः पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा पालयेन्मामकं कर्म सापल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यम् मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशिरोऽवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराक्षुतानाधा आत्मानं मे सदावतु देवदेवोत्तमः पाय देहं मेवेङ्कटेश्वरः सर्वत्र सर्वकालेषु माङ्गाम्बाजा निरीश्वरः पालयेन्मामकं कर्म चापल्यं न प्रयच्छतु ययेतद्वज्रकवचमभेद्यं वेङ्कटेशसितुः सायं प्रातः पटे नित्यम् मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः मृत्युं तरति निर्भयः इति मार्कण्डेयकृतवेङ्कटेश्वरवज्रकवचं वज्रकवचम् सम्पूर्णम्